करणम् इति धिया सत्य चंद्रशेखरेंद्र सरस्वती सत्य चंद्रशेखरेंद्र सरस्वती सत्य चंद्रशेखरेंद्र सरस्वती इति नाम्ना एतान् सर्वेपि भक्ताः स्तुवन्तः नमन्तः ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं ब्रह्मस्वरूपाः इति कृत्वा तद्विषये एतादृश नाम्ना सहित गुरुपरम्परां सर्वेपि भक्ताः ध्यात्वा गुरु अनुग्रहेण गुरोरनुग्रहादेव पुमान् पूर्णः प्रजायते प्रशान्तये अद्वैतवासना आविर्भवति नान्यथा इति उक्तं प्रणमत हृदितान् नित्यमाचार्यपादान् इति आचार्यपरम्परां सर्वेपि स्तुवन्तु तदनुग्रहेण सर्वेषां श्रेयः परम्पराः परम्परा अनुग्रहेण श्रेयः परम्पराः सर्वेपि अवाप्नुवन्ति इति चन्द्रमौळीश्वरं मत्वा सर्वेषां कृते आशीः प्रदीयते। नारायण हर हर शंकर हर हर शंकर।